ओम सच्चिदानंदरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवो विनेदुस्तं सर्वभूतहृदयं नमामि कृष्णं। यस्वानुभावमखिलश्रुतिसारमेकमध्यात्मदीपमतिथितीर्षतान्तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्यासशूनुमुपयामि गुरुं मुनीनां। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि श्रीजितोऽसि मया अनाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्वीर्येणैव कर्तव्यो दासोऽहं तव केशव। ओम श्री गोविंदाय नमः। श्री पुराण पुरुषोत्तमाय नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराण पंचम स्कंद अथ चतुर्विंशोऽध्यायः। श्रीशुकवाच अधस्तात् सवितुर्योजनायुते स्वर्भानुर्नक्षत्रवचरति तेके योषाः बमरतुं ग्रहत्वं चालभत भगवदनुकम्पया स्वयमसुरापसदः सैंहिकेयो ह्यतदर्हस्तस्य तात जन्मकर्माणि चोपरिष्टाद् वक्ष्यामः। यदस्तरणैर्मण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते 12,000 सोमस्य 13,000 राहुर्यः पर्वणि तद्व्यवधान कृद्वैरानुबन्धः सूर्या चन्द्रमसावभिधावति तन्निशम्यो भयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितमस्त्रं तत्तेजसा दुर्विशहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तमुद्युजमानश्चकित हृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततोऽधस्तात् सिद्धचारणविद्या धराणां सदनानि तावन्मात्र एव ततोऽधस्ताद्यक्षरक्षः पिशाच प्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुः प्रभाति यावन्मेघा उपलभ्यन्ते ततोऽधस्तात् शतयोजनान्तर इयं पृथिवी यावद्धंस भाषसेन सुपर्णादयः पतत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमिर्यथा सन्निवेशावस्थानमवनेरप्यधस्तात् सप्तभूविवरा एकैकशु योजनायुतान्तरेणायामविस्तारेणोपक्लिप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमिति एतेषु हि बिलस्वर्गेषु स्वर्गादप्यधिककामभोगैश्वर्यानन्दभूतिविभूतिभिः सुसमृद्ध भवनोद्याना क्रीडविहारेषु दैत्यदानवकाद्रवेया नित्यप्रमुदिता निरक्त कलत्रापत्यबन्धु सुहृदनुचरा गृहपतय ईश्वरादप्य प्रतिहत कामा माया विनोदा निवसन्ति येषु महाराजमयेन माया विना विनिर्मितः पुरो नानामणिप्रवर प्रवेक विरचित विचित्र भवन प्राकार गोपुर सभा चैत्य चत्वरायतनादिभिर्नागासुर मिथुन पारावत शुकसारिका किरण कृत्रिम भूमिभिर्विश्वेश्वर गृहोत्तम हि समलङ्कृतास्तकाशति उद्यानानि चातितरां मन इन्द्रियानन्दिभिः कुसुमफलस्तवक सुभग किशलया वन तरुचिर विटपिनां लताङ्गालिङ्गितानां श्रीभिः सुमिथुन विविध विहङ्गमजलाशयाना ममलजलपूर्णानां झषकुलोल्लङ्घन क्षुभित नीरज कुमुद कुवलयः कल्लार नीलोत्परलोहित शतपत्रादि वनेषु कीर्तनिकेतनानामेक विहाराकुल मधुर विविधस्वनादिभिरिन्द्रियोत्सवर शवैरमरलोकश्रिय मतिसहितानि यत्र भावन भय महोरात्रादिभिः कालविभागैरुपलक्ष्यते यत्र हि महाहि प्रवर शिरोमणयः सर्वं तमः प्रबाधन्ते न वा एतेषु वसताम् दिव्यौषधिरसरसायनान्नपान स्नानादिभिराधयो व्याधयो बलिः पलितजरादयस्तदेह वैवर्ण्य दौर्गन्ध्यस्वेद क्लमग्लानिरिति वयोवस्थाश्च भवन्ति न हि तेषां कल्याणानां प्रभवति कुतश्चनः मृत्युर्विना भगवत्येजसश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च अथातले यमयपुत्रोऽसुरो बलो निवसति येन वा इह सृष्टः शर्णवतिर्मायाः काष्ठनाद्यापि माया विनोद्धारयन्ति यस्य च जृम्भ
माणस्य मुखतः श्रयः स्त्रीगणा उदपद्यन्त स्वैरिण्यः कामिन्यः पुंसल्ल इति या वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाकेन साधयित्वा स्वविलासावलोकनानो रागस्मितसंलापोपगूहनादिभिः स्वैरं किल रमयन्ति यस्मिन्नुपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहमित्ययुत महागजबलमात्मानमभिमन्यमानः कथते मदान्धैव ततो धस्ताद्वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापति सर्वोपबृंहणाय भवो भवान्यासः मिथुनीभूत आस्ते यतः प्रवृत्ता सरित्प्रवरा हाटकी नाम भवयोर्वीर्येण यत्र चित्रभानुर्मातरीश्वना समिध्यमान ओजसा पिबन्ति तन्निष्ठ्यूतं हाटकाख्यं सुवर्णं भूषणेनासुरेन्द्रावरोधेषु पुरुषः सह पुरुषीभिर्धारयन्ति ततो धस्तात्सुतले उदारश्रवः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेनादितेर्लब्धकायो भूत्वा बटुवामनरूपेण पराक्षिप्तलोकत्रयो भगवद्विन्दनुकम्पयैव पुनः प्रवेशित इन्द्रदिश्वविद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेण राधयंस्तमेव भगवन्तमाराधनीयमुपगत साद्वस आस्ते धुराभि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तद् भगवत्यशेष जीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपमन्पन्ने परया श्रद्धया परमादर समाहित मनसा सम्प्रतिपादितस्य साक्षादपवर्गद्वारस्य यद्बिलनिलयैश्वर्यं यस्य हवाव च्युतपतनप्रस्खलनादिषु विवशः सकृन्नामाभिगृह्णन् पुरुषः कर्मबन्धनमञ्जसा विधुनोति यस्य हयैव प्रतिपादनं मुमुक्षवोऽन्यथैः वोपलभन्ते तद्भक्तानामात्मगतां सर्वेषामात्मन्यात्मद आत्मतयैव न वै भगवान् नून मनुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिः मोषणं मायामय भोगैश्वर्यमेवा तनुतेति यत्तद् भगवता नधिगतान्योपायेन याचयाच्छलेनापहृत स्वशरीरावशेषित लोकत्रयो वरुणपाशैश्च सम्प्रति मुक्तो गिरिधर्यां चापविद्ध इति होवाच नूनं बतायं भगवानर्थेषु न निष्णातोः योषाविन्द्रो यस्य सचिवो मन्त्राय वृत एकान्ततो बृहस्पतिस्तमतिहाय स्वयमुपेन्द्रेणात्मानमया च तात्मनश्चाशिषो नो एव तद्दास्यमिति मति गम्भीरवयसः कालस्य मन्वन्तरपरिवृत्तं कियल्लोकत्रयमिदं यस्यानुदास्यमेवास्मत्पितामहः किल बभ्रे न तु स्वपित्र्यं यदुताः कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथमहमृजितकषायः को वास्मद्विधः परिहीण भगवदनुग्रह उपजिगमिषतीति तस्यानुचरितमुपरिष्टाद् विस्तरिष्यते यस्य भगवान् स्वयमखिल जगद्गुरुर्नारायणो द्वारि गदापाणिरवतिष्ठते निजजनानुकम्पित हृदयो येनाङ्गुष्ठेन पदा दशकन्धरो योजनायुतायुतं दिग्विजय उच्चाटितः ततो धस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्धः स्वपुरत्रयस्तत् प्रसादाल्लब्धपरो माया विना माचार्यो महादेवेन परिरक्षितो विगत सुदर्शनाभयो महीयते ततो धस्तान् महातले काद्रदेयाणां सर्पाणां नैकशिरसां क्रोधवशो नाम गणः कुहग तक्षक कालीय सुषेणादिप्रधाना महाभोग भगवन्तः पतत्रिराजाधिपतेः पुरुषबहादन भरत बुद्धिजमानमानः स्वकलत्रापत्य सुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततो धस्ताद्रसातले दैत्या दानवः पणयो नाम निवातकवचः कालेया हिरण्यं पुरवासिन इति विबुधप्रत्यनेका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहत बलेपा विलेशया इव वसन्ति एवै शरमयेन्द्रदुहत्या बाग्भिर्मन्त्रवर्णाभिरिन्द्राद् बिभ्यति ततो धस्तात् पाताले नागलोकपतयो वासुकी प्रमुखः शङ्खकुलिकमहाशङ्ख श्वेतधनञ्जय धृत राष्ट्रशङ्खचूड कम्बलाश्वतरदेव तद्दादयो महाभोगिनो महामर्षा निवसन्ति येषां वै 5-7 शतसहस्रशीर्ष
सहस्राणां फणासु विरचिता मणयो रोचिष्णवः पातालविवरतिमिरनिकरं स्वरोचिषा विधमन्ति। इति श्रीमद्भागवते पारमहंस्यां पंचमस्कन्धे राहुवादिस्थितिबिल स्वर्गमर्यादा निरूपणं नाम 14विंशोऽध्यायः। श्रीहरये नमः। भक्तिसुतोत्तरप्रेमैकरूपा सहसा विलासित श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि वदन्ति। अथ पंचविंशोऽध्यायः। श्रीशुकोवाच तस्य मूलदेशे 30 योजनसहस्रान्तर आस्ते या वै कला भगवतस्तामसि समाख्यातानन्त इति सा तृतीया द्रष्टदृश्ययोः सङ्कर्षणमहमित्यभिमानलक्षणं यं सङ्कर्षणमित्याचक्षते यस्येदं क्षितिमण्डलं भगवतोऽनन्तमूर्तेः सहस्रशिरस एकस्मिन्नेव शीर्षणि ध्रियमाणं सिद्धार्थ इव लक्ष्यते यस्य हवा इदं कालेनोपशं जिहीर्षतो मर्षविरचितरुचिरभ्रमद भ्रुवोरन्तरेण साङ्कर्षणो नाम रुद्र एकादश व्यूह स्त्रक्षस्त्रिशिखं शूलमुत्तहं भयं तिष्ठत यस्याङ्घ्रि कमलयुगलारुण विशद नख मणिषण्डमण्डले स्वहीपतयः सहसा त्वतरसभै रेकान्तभक्तियोगेन वनमन्तः स्ववदनानि परिस्फुरत कुण्डल प्रभामण्डितगण्डस्थलान्यतिमनोहराणि प्रमुदितमनसः खलु विलोकयन्ति यस्यैव हि नागराजकुमार्य आशिष आशासनाश्चार्वङ्गवलय विलसित विशद विपुल धवल शुभगरुचिरभुज रजतः स्तम्भेष्वगुरुचन्दन कुङ्कुम पङ्कानुलेपेनावलि उपमानास्तदभिमर्शनोन्मथित हृदय मकरध्वजा वेशरुचिरललितस्मितास्तदनु रागमद मुदित मदविघूर्णितारुणकरुणावलोकनयन वदनारविन्दं सव्रीडं किल विलोकयन्ति स एव भगवानन्तोऽनन्तगुणार्णव आदिदेव उपसंहृता मर्षरोषवेगो लोकानां स्वस्तय आस्ते ध्यायमानः सुरासुरोरगसिद्धगन्धर्वविद्याधर मुनिगणैरनवरत मदमुदित विकृत विफललोचनः सुललित मुखरिकामृतेनाप्यायमानः स्वपार्षद विबुध यूथपतिना परिम्लान रागनवतुलसिकामोदमध्वाशवेन माद्यन् मधुकर व्रात मधुरगीत श्रियं वैजयन्तीं स्वां वनमालां नीलभाषा एककुण्डलो हलककुदिः कृतशुभगसुन्दर भुजो भगवान् माहेन्द्रो बारणेन्द्र इव काञ्चनीं कक्ष्यामुदारलीलो बिभर्ति स एष एव मनुसुतो ध्यायमानो मुमुक्षूणामनादिकालकर्मवासनाग्रथित विद्यामयं हृदयग्रन्थिं सत्वरजस्तमोमय मन्त्रहृदयं गत आशु निर्भिनत्ति तस्यानुभवान् भगवान् स्वयंभुवो नारदः सह तुम्बुरुणा सभायां ब्रह्मणः संश्लोकयामास उत्पत्तिस्थितिलय हेतवोऽस्य कल्पः सत्त्वाद्यः प्रकृतिगुणा यदीक्षयासन् यद्रूपं ध्रुवमकृतं यदेकमात्मं नानाधात् कथमुह वेदयस्य तस्य ब्रह्म मूर्तिं नः पूर्वकृपया बभार सतं संशुद्धं सदसदिदं विभाति यत्र यल्लीला मृगपतिराददे न बद्या मादातुं स्वजन मनां सुदारवीर्यः यन्नाम श्रुतमनुकीर्तयेदकस्मादार्तो वा यदि पतितः प्रलम्बनाद्वा हन्त्यमहः सपदि निर्णामशेषमन्यं कं शेषात् भगवत आश्रयेण मुमुक्षुः मूर्धन्यर्पितमणुवत् सहस्रमूर्धो भूगोलं सरिदसमुद्रसत्त्वम् अनन्त्यादनिमित विक्रमस्य भूम्नः को वीर्याण्यधिगणयेत्यसहस्रजिह्वः एवं प्रभावो भगवानन्तो दुरन्तवीर्योरुगुणानुभावः मूले रसायाः स्थितात्मतन्त्रो यो लीलयास्मां स्थितये बिभर्ति एता हे बेह निर्भिरूपगन्तव्यागतयो यथा कर्म विनिर्मिता यथोपदेशमनुवर्णिताः कामान् कामयमान हि एतावतीर्हि राजन् पुंसः प्रवृत्तिलक्षणस्य धर्मस्य विपाकगतयः उच्चावचा विषदृशा यथा प्रश्नं व्याचखे किमन्यत् कथयाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां पंचमस्कन्धे भूविवर विद्युपवर्णनं नाम पंचविंशोऽध्यायः। श्रीहरये नमः। षड्विंशोऽध्यायः। राजोवाच महर्ष एतद् वैचित्र्यं लोकस्य कथमिति ऋषिरुवाच त्रिगुणत्वात् कर्तुः सर्वया कर्मगतयः पृथग्विधाः सर्वा एव सर्वस्य तारतम्येन भवन्ति अथेदानीं प्रतिषिद्धलक्षणस्याधर्मस्य तथैव कर्तुः श्रद्धाया वैसादृश्यात् कर्मफलं विषदृशं भवति या ह्यनाद्य विद्यया कृतकामानां तत्परिमाणां लक्षणाः श्रितयः सहस्रशः प्रवृत्तास्तासां प्राचुर्येणानि वर्णयिष्यामः। राजोवाच नरकानां भगवन् किं देशविशेषः अथवा बहिस्त्रिलोक्य आहो सिदन्तराल इति ऋषिरुवाच
अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणस्यामधस्तात् भूमेरुपरिष्टाच्च जलादेश्यामग्निस्वाप्तादयः पितृगणा दिशि स्वानां गोत्राणां परमेण समाधिना सत्या एवाशिष आशासन निवसन्ति यत्र बाबु भगवान् पितृराजो वैवस्वतः स्वविषयं प्रापितेषु स्वपुरुषैर्जन्तुषु सम्परेतेषु यथा कर्माबद्धं दोषमेवानुल्लङ्घित भगवच्छासनः सगणोदमं धारयति तत्र हैके नरकानेकविंशति गणयन्ति अथ तांस्ते राजन्नामरूपलक्षणतो नुक्रमिष्यामष्टामिश्रोद्धतामिश्रो रौरवो महारौरवः कुम्भिपाकः कालसूत्रमशिपत्रवनं शुकरमुख मन्धकूपः कृमिभोजनः सन्नं संस्तप्तशूर्मिर्वज्रकण्टकशाल्मली वैतरणी विपुयोधः प्राणरोधो विशेषणं लालावक्षः सारमेयादनमभिचिरायः पानमिति किञ्च क्षारकर्दमो रक्षो गणभोजनः शूलप्रोतो दण्डशुको वटनिरोधनः पर्यावर्तनः शुचि मुखनित्यष्टाविंशतिर्नरका विविधयातना भूमयः तत्र यस्तु परवित्तापत्यकलत्राण्यपहरति सहि कालपाशबद्धो यमपुरुषैरति भयानकैस्तामिश्रे नरके बलान्निपात्यते अनशनानुदपानदण्डताडन संतर्जनादिभिर्यातनाभिर्यात्यमानो जन्तुर्यत्र कस्मलं समासादित एकदैव मूर्छामुपयाति तामिश्रप्राये एवमेवान्धतामिश्रे यस्तु वञ्चयित्वा पुरुषं दारादीनुपयुङ्क्ते यत्र शरीरे लिपात्य मानो यातनास्तु दिवे वेदनया नष्टमतिर्नष्टदृष्टिश्च भवति यथा वनस्पतिर्दृश्यमाना मूलस्तस्मादन्धतामिश्रमस्तमुपदिशन्ति यष्टिह वा एतदहमिति ममेदमिति भूतद्रोहेण केवलं स्वकुटुम्बमेवानुदिनं प्रपुष्णाति स तदिह विहाय स्वयमेव तदशुभेन रौरवे निपतति एत्विह यथैवा मुना विहिंसिता जन्तवः परत्र यातनामुपगतं त एव रुरवो भूत्वा तथा तमेव विहिंसन्ति तस्मात् रौरवमित्याहुरुरिति सर्पादति क्रूरसत्त्वस्यापदेशः एवमेव महारौरवो यत्र निपतितं पुरुषं क्रव्यादा नाम रुरवस्तं क्रव्येण घातयन्ति यः केवलं देहं भरः यष्टिह वा उग्रः पक्षिणो वा प्राणत उपरन्धयति तमपकरुणं पुरुषादैरपि विगर्हितममुत्र यमानुचरः कुम्भिः पाके तप्ततैले उपरन्धयन्ति यष्टिह पितृविप्रब्रह्मधृगसवकालसूत्रसंज्ञके नरके अयुतयोजन परिमण्डले ताम्रमये तप्तखले उपरि अधस्तादग्निर्गाभ्यामति तप्यमानेर्भिनिवेशितः च्युतपिपासाभ्यां च दह्यमानान्तर्बहिः शरीर आस्ते शेते चेष्टते वतिष्ठति परिधावति च यावन्ति पशुरोमाणि तावद्वर्षसहस्राणि यष्टिह वै निजभेदपथादना पद्यपगतः पाखण्डं चोपगतस्तमश्रीपत्रवनं प्रवेश्य कषया प्रहरन्ति तत्र हासाभितस्ततो धावमान उभयतो धारैः स्थालवनाशिपत्रैश्छिद्यमान सर्वाङ्गो हा इहो हतोऽस्मीति परमया वेदनया मूर्छितः पदे पदे निपतति स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते यष्टिह वै राजपुरुषो वा दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापीयान् नरके मूत्र शूकरमुखे निपतति तत्रातिबलैर्विनिष्पिष्यमाणा वयवो यथैदेहेच्छुखण्ड आर्तस्वरेण स्वनयन् क्वचिन् मूर्छितः कस्मलन्मुपगतो यथै देहादृष्टदोषा उपरुधः यष्टिह वै भूतानामीश्वरोः प्रकल्पितवृत्तीनामविविक्तपरव्यथानां स्वयं पुरुषोपकल्पितवृत्तिर्विविक्त परव्यथो व्यथामाचरति स परत्रान्धकूपे तदभिद्रोहेण निपतति तत्र हासौतैर्जन्तुभिः पशुमृगपक्षिसरीसृपैर्मशक यूकाः मतकुणमक्षिकादिभिर्ये के चाभिद्रुग्धास्तैः सर्वतोभिद्रुह्यमाणस्तमसि
विहत निद्रा निर्वृत्तिरलब्धावस्थानः परिक्रामति यथा कुशरीरे जीवः यष्ट्य वा असंविभज्या स्नाति यत्किञ्चित् चनोपनत मनिर्मित पञ्चयज्ञो वायस संस्तुतः स परत्र कृमिभोजने नरकाधमे निपतति तत्र शतसहस्रयोजने कृमिकुण्डे कृमिभूतः स्वयं कृमिभिरेव भक्ष्यमाणः कृमिभोजनो यावत् तदप्रहुतादो निर्विशेषमात्मानं यातयते यस्तिह वै स्तेन बलाद्वाद् हिरण्यरत्नादीनि ब्राह्मणस्य वापहरत्यन्यस्य बाणापदि पुरुषस्तमो मूत्र राजन् यमपुरुषा अयस्मयैरग्निपिण्डैः सन्दंशैस्त्वचि निष्कुशन्ति यष्टिह वा अगम्यं स्त्रियमामगम्यं वा पुरुषं योषितभिगच्छति तावमूत्र कषया ताडयन्नस्ति मातिग्मया शूर्म्या लोहमया पुरुषमालिङ्गयन्ति स्त्रियं च पुरुषरूपया शूर्म्या यस्तिह वै सर्वाभिगमस्तममूत्र निरये वर्तमानं वज्रकण्टकशाल्मलिमारोप्य निष्कर्षन्ति एत्विह वै राजन्य राजपुरुषा वा अपाखण्डा धर्मसेतुं भिन्नन्ति ते सम्परेत्य वैतरण्यां निपतन्ति भिन्नमर्यादास्तस्यां निरयपरिखाभूतायां नद्यां यादो गणैरितस्ततो भक्ष्यमाणा आत्मना न वियुज्यमानाश्चाशुभिरुह्यमानः स्वाधे स्वाघेन कर्मपाकमनुस्मरन्तो बिड्मूत्रमपूयशोणित केशनखास्थि मेदो मांसबसावाहिन्यामुपतप्यन्ते एत्विह वै वृषलीपतयो नष्टशौचाचारनियमास्त्यक्तलज्जाः पशुचर्यां चरन्ति ते चापि प्रेत्य पूय बिड्मूत्रश्लेष्ममलापूर्णानवे निपतन्ति तदेवातिबिभत्सितमश्नन्ति एत्विह वै स्वगर्दभपतयो ब्राह्मणादयो मृगया विहारा अखिलखे च मृगान् निघ्नन्ति तानपि सम्परेतान् लक्ष्यभूतान् यमपुरुषा इषुभिर्विघ्नन्ति एत्विह वै दाम्भिका दम्भयज्ञेषु पशून् विशसन्ति तान् मुस्मिन् लोके वैशसे नरके पतितान् निरयपतयो यातयित्वा विशसन्ति यस्तिह वै सवर्णां भार्यां द्विजोरतः रेतः पाययति काममोहितस्तं पापकृतममुत्र रेतः कुल्यायां पातयित्वा रेतः सम्पाययन्ति एत्विह वै दस्य भोग्निदा गर्दा ग्रामान् साथान् वा विलुम्पन्ति राजानो राजभटा वा तांश्चापि परेते यमदूता बद्धदंष्टाः श्वानः सप्तशतानि दुषति सर्वशं खादन्ति यस्तिह वा अन्तं वदति साक्षे द्रव्यविनिमये दाने वा कथञ्चित् स वै प्रेत्य नरके मत्यद्धः शिरानिरवकाशे योजना शतोत्सायादिगिरिमूर्ध सम्पाद्यते यत्र जलमिव स्थलमस्म पृष्ठमवभासते तद्वीचिमत्तिलशो विशीर्यमाण शरीरो न म्रियमाणः पुनः रोपितो निपतति यष्टिह वै विप्रो राजन्यो वैश्यो वा सोमपीठस्तत्कलत्रं वा सुरामृतस्तोति वा पिबति प्रसादतस्तेषां निरयं नीता न सुरसि मुरसि पराक्रम्यास्य बनिना द्रवमाणं काष्णायसं निषिञ्चन्ति अथ च यस्तिह वा आत्मसम्भावनेन स्वयमधमो जन्मतपो विद्याचारवर्णाश्रमवतो वरीयसो न बहुमन्येत स मृतक एव मृताक्षारकर्दमे निरये वाक्षीरा निपातितो दुरन्ता यातना ह्यन् यस्मिते एत्विह वै पुरुषः पुरुषमेधेन यजन्ते यास्तस्त्रियो नृपशून् खादन्ति तांस्ते पशव इव निहता यमसदने यातयन्तो रक्षोगणः सैन्यसौनिका इव स्वधितिना वदा या मिश्रिक पिबन्त नृत्यन्ति च गायन्ति च हृष्यमाणा यथेह पुरुषादः एतिह वा अनागशोरण्ये ग्रामे वा वैश्रम्भकैरूपस्थितानूप विश्रम्भय्य जिजीविषुनशूलसूत्रादिषुपप्रोतान् क्रीडनकतया यातयन्ति तेऽपि च प्रेत्य यमयातनासु शूलादिषु प्रोताहत मनः मानः क्षुत्रिभ्यां चाभिहतः कङ्कवदादिभिश्चेतस्ततस्तिग्म तुण्डैराहन्यमाना आत्मसमलं स्मरन्ति एत्विह वै भूतान्युद्वेजयन्ति नरा उल्बणस्वभावा यथा दण्डशूकास्तेऽपि प्रेत्य नरके दण्डशूकाखे निपतन्ति यत्र नृपदण्डशूकाः पञ्चमुखाः सप्तमुखा उपसृत्य ग्रसन्ति तथा यथा विलेशयान् एत्विह वा अन्धावट कुशूलगृहादिषु भूतानि निरुन्धन्
निरुन्धन्ति तथा मूत्र तेष्वेवोपदेश्य सागरेण बन्निना धूमेन निरुन्धन्ति यष्टिह वा अतिथि नभ्यागतान् वा गृहपति रसक्रीदुपगतमनिर्दिधक्षुरिव पापेन चक्षुषा निरीक्षते तस्य चापि निरये पापदृष्टिः रक्षिणी वज्रतुण्डाग्रिध्राः कङ्ककाकभटादयः प्रसह्योरुबलादुत्पाटयन्ति यष्टिह वा आढ्याभिमतिरहं कृति स्थिर्यप्रेक्षणः सर्वतोभिविशङ्की अर्थदयनाशचिन्तया परिशुष्यमाण हृदयवदनो निर्वृतिमनवा भगतो ग्रह इवाचमभिरक्षति स चापि प्रेत्य तदुत्पादनोत्कर्षण संरक्षण समरग्रह शुचिमुखे नरके निपतति यत्र वित्तग्रहं पापपुरुषं धर्मराजपुरुषा बालिका इव सर्वतोङ्गेषु सूत्रैः परिवयन्ति एवं विधा नरका हिमालये सन्ति शतशः सहस्रशस्त्रेषु सर्वेषु च सर्व एवा धर्मप्रतिकेचिदिहोदिता अनुदिताश्चावनिपते पर्यायेण दिशन्ति तथैव धर्मानुवर्तिन इह इतरत्र इह तु पुनर्भवे त उभयशेषाभ्यां निदिशन्ति निवृत्तिलक्षणमार्ग आदावेव व्याख्यातः एतावानेव अण्डकोशो यश्चतुर्दशधा पुराणेषु विकल्पित उपगीयते यत्तद्भगवतो नारायण साक्ष्यान्मः पुरुषस्य स्थविष्टं रूपमात्ममाया गुणमयमनुवर्णितमादृतः पठति शृणोति श्रावयति स उपज्ञेयं भगवतः परमात्मनो ग्राह्यमपि श्रद्धा भक्तिविशुद्ध बुद्धिर्वेद शुक्लास्थूलं तथा सूक्ष्मं रूपं भगवतो यतिः स्थूले निर्जितमात्मानं शनैः सूक्ष्मं धिया नयेदिति भूद्वीपवर्षसरिदा गृणभः समुद्र भूद्वीपवर्षसरिदा गृणभः समुद्र पातालदिं नरकभागणलोकसंस्था गीता मया तव नृपात् भूतमेश्वरस्य स्थूलं वपुः सकलजीवनिकाय धाम इति श्रीमदात्मापुराणे वैयासिकमठवशास्त्रं पारमहंस्यां संहितायां पञ्चमस्कन्धे नरकादिवर्णनं नाम षड्विंशोऽध्यायः श्रीहरये नमः इति पञ्चमस्कन्धे समाप्तः श्री हरि ओम तत्सत् श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहेतु वसामितमेत देव गोविंद दामोदर माधवेति ओम नमो भगवते वासुदेवाय श्रीमद्महापुराण षष्ठस्कन्धः अथ प्रथमोऽध्यायः राजोवाच निवृत्तिमार्ग कथित आदौ भागवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यद् संसिद्धिः प्रवृत्तिलक्षणस्यैव त्रैगुण्य विषयो मले योषा बलिना प्रकृतिर्गुणसर्गः पुनः पुनः अधर्मलक्षणानां नरकाशानुवर्णितः मन्वन्तरश्च व्याख्यात आद्यः स्वयंभुवो यतः प्रियव्रत तानपादवंशस्थचरितानि च द्वीपवर्षसमुद्रादि नदी उद्यानव वनस्पतिन धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजद्विभु अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयातनान्नेतानेयात्तन्मे व्याख्यातुमर्हसि श्रीशुकोवाच न चेदिहैवा पचितिं यथामहसः कृतस्यहं कुर्यान्मन उक्तिपाणिभिः ध्रुवं सवै प्रेत्य नरकानुपैति ये कीर्तिता मे भगवतस्तिग्मयातनः तस्मात् पुरैवास्विह पापनिष्कृतो यते तन्मृत्योरविपद्यतात्मना दोषस्य दृष्ट्वा गुरुलाघवं यथा विषक् चिकित्सेतरुजां दीन्निदानविदराजोवाच दिष्टश्रुताभ्यां यत् पापं जानन्नप्यात्मनो हितम् करोति भूयो विवशः प्रायश्चित्तमथो कथं क्वचिन् निवर्तते भद्रात् क्वचित् चरति तत्पुनः प्रायश्चित्तमतो पार्थं मन्ये कुञ्जरशौचवद शीर्षुकोवाच कर्मनिर्हारो न ह्यात्यन्तिक ईशते अविद्वदधिकारित्वात् प्रायश्चित्तं विमर्शनं नाश्नतः पथमेवान्नं व्याधयोभिः भवन्ति एवं नियमकृद्राजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञः सदयान्वितः क्षिपन्त्येवं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणः अघं दुनन्ति काष्णेन निहारमेव भास्करः न तथा भगवान् राजन् पूयेत तपादिभिः यथा कृष्णार्पित प्राणस्त
पुरुषनिसेवया सधृचिनो ह्ययं लोके पन्थाः क्षेमो कुतो भयः सुशीलाः साधवो यत्र नारायणपरायणः प्रायश्चित्तानि चीर्णानि नारायणपरामुखं न पुनन्ति राजेन्द्र शूरा कुम्भमिवापगाः सकृन्मनः कृष्णपद अरविन्दयोर्निवेशितं तद्गुणरागीयैरिह न ते यमं या पाशभृतश्च तद्भटां स्वप्नेऽपि पश्यन्ति चीर्णनिष्कृताः अत्र चोदाहरन्तीममितिहासं पुरातनं गीतानां विष्णुयमयोः संवादस्थं दिवोः धने कामिकुब्जे द्विज कश्चित् दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्यः संसर्गदूषितः वन्द्यक्ष कैतवैश्चोर्यैर्गर्हितां वृत्तिमास्थितः बिभ्रत्कुटुम्बशुचिर्यात यामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् नष्टाशीत्यायुष समः तस्य प्रवयसः पुत्र दश तेषां तु योः वयमः बालो नारायणो नाम्ना पितृश्च दैतो भृशं स बद्ध हृदयस्तस्मिन् नर्भके कलभाषणे निरीक्षमाणस्तल्लीलां स्मुमुदे जरठो भृशं पुञ्जानः प्रतिगन् खादन् बालकस्य यन्त्रितः बोधयन् पापयन् मूढो न वेगागतमन्तगं स एवं वर्तमानोग्यं मृत्युकाल उपस्थितिं मतिं चकार तनये बाले नारायण भये सपाशहस्तां स्त्रीं दृष्ट्वा पुरुषान् भृशदारुणान् वक्रतुण्डान् ऊर्ध्वरों न आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाभयं प्लाजितेन स्वरेणोच्चैराजुहावाकुलेन्द्रियः निशम्यम्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तुर् नाम महाराज पार्षदः सहसा पदं विकर्षतोऽन्तर्हृदया दासीपति मजामिलं यमप्रेषन् विष्णुदूता वारयामाशुरोजसा ऊचुर्निषेधितास्तांस्ते वैवस्वत पुरः सराः केयूयं प्रतिषेधारु धर्मराजस्य शासनं क्वशदा कुत आयातः कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमः सर्वे परम्परा साक्षात् पीतकौशेयवाससः किरीटिनः कुण्डलिनो नलसत्पुष्करमालिनः सर्वे च नूत्नवयसः सर्वे चारुचतुर्भुजाः धनुर्निषङ्गाशी गदा शङ्खचक्राम्बुजा श्रियः दिशो भीतिमिरालोकः कुर्वन्तः स्वेन रोचिषा किमर्थं धर्मपालस्य किं करान्नो निषेधथ श्रीशुकवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्युचुः प्रच्छेदं मेघनिर्घादया गिरा विष्णुदूता उचुः युमे धर्मराजस्य यदिर्देशकारिणः वृत्तधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथं स्वीक्रियते दण्डः किं वास्य स्थानं मीप्सितं दण्डः किं कारिणः सर्वे आहोषीति कतिचिन्नृणां यमदूता उचुः वेदप्रणिहितो धर्मो धर्म ह्यधर्मस्तद् विपर्ययः वेदो नारायणः साक्षात् स्वयं भूरिति सुश्रुम येन स्वाध्याः स्वधाम्नेशी भावा रजसत्तमोमयः येन स्वधाम्न्यमी भावा रजसत्तमोमया गुणानां क्रियारूपैर्विभाव्यन्ते यथा तथं सूर्योऽग्निखं मरुद्गावः सोम सन्ध्यानि दिशः कं कुः कालो धर्म इति हेते दैह्यस्य साक्षिणः एतैरधर्मो विज्ञातः स्थानं धर्मस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानघाकारिणां युगुणसङ्गोऽस्ति विदेहवान् ह्य कर्मकृतेन यावान् यथा धर्मो विह सन्निहितः स एव तत्फलं भुङ्क्ते य तथा तावदमुत्र वै यथेह देवप्रवरास्त्रै विध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात् तथा नेत्रानुमीयते वर्तमानो न्ययः कालो गुणाभिज्ञापको यथा एवं जन्मान्यतो न्ययोरेतद्धर्मनिदर्शनं मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानुजः यथा तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्म स्मृतिस्तथा पंचभिः कुरुते स्वार्थं पंचवेदार्थ पंचभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशो स्मृते तदेतद् षोडशकलं लिङ्गं सत्त्रयमहत् धत्तेऽनुसंसृतिं पुंसि हर्षशोकभयार्तिदां देहज्ञोचित षड्वर्गोन्नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यति श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जीवे स्वामी देव गोविंद दामोदर माधवेति बोलिए श्री गोविंद भगवान की जय, जय